तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः
धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना
तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्याश्च एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्याश्च एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्याश्च एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्याश्च एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्याश्च एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्याश्च एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्याश्च एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्याश्च एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्याश्च एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्याश्च एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्याश्च एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्याश्च एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्याश्च एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्याश्च एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्याश्च एव निवृत्तात्मजभृत्यदारा
येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः
धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना
तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तेव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तेव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तेव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तेव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तेव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तेव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तेव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तेव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तेव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तेव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तेव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तेव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तेव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तेव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तेव निवृत्तात्मजभृत्यदारा
येषां चदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा धन्यास्ते एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गा
धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना तेषां मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्याश्च एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना।